आम् प्रार्थनां करोतु कृपया। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। नमः सर्वेभ्यः पुनरेकवारं। तर्हि अत्र अहं स्क्रीन् शेर् करोमि। दृश्यते खलु? आम्। अस्तु, तर्हि वयं प्रायः एतस्य सर्वं पठनं न अभवत् खलु? करणं पठनीयं महोदय। कर्मकारकं समाप्तम्। इदमवधेयं पठितं वा? एतत् परिच्छेदं प्रायः न पठितवत्या। न इदम् अवधेयं न न पठितवन्तः। पठितम्। अस्तु अस्तु, तर्हि पठतु, विद्यामहोदय एव पठतु। तर्हि सर्वेषां धातु एकनिमिषं, तस्मात् पूर्वम् एतावत्पर्यन्तम् अस्माभिः किं पठितम् इत्युक्ते प्रायः तत्र गतकक्षायां शैलजा महोदया न आगतवती, पुनरेकवारं वदामि। आं महोदय, धन्यवादः। महोदय, यदि वयं पञ्चमे पुटे उपरि बालः ग्रामं गच्छति इति तत्रात् आरभ्य पठामः किञ्चित् वरमेव पुनरभ्यासमपि भवति। पञ्चमे पुटे वा? तर्हि अत्र किं किमस्ति? बालः ग्रामं गच्छति, ग्रामं धातोः अर्थः इत्यत्र आरभ्य खलु वा तस्मात् पूर्वमेव? एकवारं पठामः चेत् पञ्चमे पुटे, परन्तु भवान् वदतु, पुनरावर्तं वदतु महोदय। पञ्चमे पुटे इत्युक्ते अत्र अत्र एव। तस्मात् पूर्वम् एतम् इत्यत्र आरभ्य वा? धात्वार्थः न न, अत्र एव बालः ग्रामं गच्छति इत्येव पञ्चमे पुटे एव। आमामाम्, एकनिमिषम्। अत्र कारकं धात्वर्थः इत्यत्र आरभ्य खलु? तर्हि पुनरेकवारं वदामि, सर्वेषां सौकर्यं भवेत् तेन। तर्हि कारकस्य विषयः किम् इत्युक्ते किं नाम कारकम् इत्यत्र वयं पुनरेकवारं द्रक्ष्यामः। किं नाम कारकम् इत्यस्य उत्तरमस्ति क्रियान्वयी कारकम्। तस्य सुलभतया अर्थस्य अवगमनं कुर्मः चेत् वाक्ये क्रियापदमस्ति, वाक्यम् अस्ति चेत् क्रिया तु अस्ति एव। यथा अत्र वाक्यस्यापि व्याख्या कृता अस्ति खलु, अत्र पश्यन्तु, किं नाम वाक्यम्। कारकान्विता क्रियावाक्यं। तर्हि अत्र क्रियावाक्यम् इति मुख्यमस्ति, वाक्यमस्ति चेत् क्रिया अस्ति एव इति मुख्यविषयः। तर्हि वाक्ये क्रिया अस्ति, तदनन्तरं सा क्रिया कारकैः अन्विता अस्ति इति अन्यः विषयः। मुख्यविषयः किम् अस्ति? अत्र वाक्यमस्ति चेत् क्रिया अस्ति, तदनन्तरं किम् अस्ति? तर्हि वाक्ये यानि पदानि सन्ति तेषु किञ्चित् पदं क्रियापदमस्ति, अन्यानि पदानि, सर्वाणि इति न, किन्तु बहूनि पदानि तत्र क्रियया सह अन्वेति। तर्हि कारकान्विता क्रिया वाक्यम् इति संज्ञा कृता अस्ति वाक्यस्य। किं नाम कारकम् इत्युक्ते क्रियान्वयी कारकम्। अत्र उदाहरणम् अस्माभिः दृष्टमस्ति, तदेव पुनरेकवारं द्रक्ष्यामः। अयोध्याः राजा गां हस्तेन विप्राय गोष्ठात् गङ्गातीरे ददाति इति वाक्यम्। तर्हि एतद् वाक्यं दृष्ट्वा अस्माकं मनसि कश्चन बोधः जायते। तर्हि कः बोधः जायते? अत्र दानक्रिया भवति इति बोधः जायते खलु, दानक्रिया भवति। ददाति इति क्रियापदम् अत्र काचित् दानक्रिया भवति इति सूचयति स्पष्टतया। तदनन्तरम् अहं विवक्षानुगुणं प्रश्नान् पृच्छामः।
कः ददाति, किं ददाति, केन ददाति, एतादृशाः प्रश्नाः तत्र भवन्ति। तर्हि प्रत्येकस्य प्रश्नस्य उत्तरं ज्ञात्वा तस्य पदस्य प्रयोजनं किमस्ति इति वयं जानीमः, तस्यैव कारकम् इति वदामः। उदाहरणार्थं कः ददाति, राजा ददाति, तर्हि राजा इति कर्तृकारकम्। किं ददाति, गां ददाति, तर्हि गौः इति कर्मकारकम्। एतादृशम्। तत्र अयोध्यायाः राजा, अयोध्यायाः इति प्रश्नस्य इति पदम् उत्तररूपेण प्राप्स्यामः तर्हि कः वा प्रश्नः भवेत्? कस्य ददाति इति प्रष्टुं न शक्नुमः खलु। कस्याः राजा? सत्यं, किन्तु क्रियापदं क्रियाम् अनुसृत्य, क्रियाम् आश्रित्य प्रश्नः प्रष्टुं न शक्नुमः यस्य प्रश्नस्य उत्तरे अयोध्या इति भवति। तस्मात् कारणात् अयोध्यायाः इत्यस्य कारकत्वं न भवति। तत् स्पष्टं खलु? आम्। अन्येषां पदानाम् उत्तररूपेण प्राप्तुं शक्नुमः यदा क्रियाम् आश्रित्य प्रश्नान् पृच्छामः। उदाहरणार्थं कः ददाति, किं ददाति, केन ददाति इत्यादयः। अयोध्या इति उत्तररूपेण प्राप्तुं न शक्नुमः यदि वयं क्रियाम् आश्रित्य कश्चन अपि प्रश्नं पृच्छामः। तर्हि कस्य कः ददाति तत्र एव उत्तरं भवितुम् अर्हति किल? अयोध्यायाः राजा कः ददाति, सः एव ददाति। न, एकमेव पदम् उत्तररूपेण प्राप्स्यामः चेत् राजा इत्येव प्राप्यते खलु। अयोध्या इति अस्ति, किञ्चित् अस्ति सत्यं, किन्तु साक्षात् क्रियया सह न अन्वेति। अयोध्या इति साक्षात् क्रियया सह न अन्वेति। अन्वेति इत्युक्ते सम्बन्धं प्राप्नोति इति स्पष्टं। तर्हि अग्रिमः विषयः अस्ति धातोः अर्थः। धातुः इत्युक्ते किम्? धातुः इत्यनेन क्रियार्थं बोधयति। क्रियार्थं, क्रिया अस्ति इति, धातुः अस्ति चेत् क्रिया अपि अस्ति एव इति स्पष्टम्। धातुः अस्ति चेत् क्रिया तु अस्ति एव। तदनन्तरं प्रश्नः उदेति धातोः अर्थः कः? तर्हि अत्र किम् उक्तमस्ति? धातोः अर्थः द्विधा अस्ति। कौ तौ अर्थौ इत्युक्ते एकं तु अस्ति धातोः फलम् इति अर्थः, द्वितीयः अस्ति व्यापारः इति अर्थः। फलम् इत्युक्ते किं? तर्हि कश्चनापि धातुः भवतु, तं धातुं तस्य धातोः या क्रिया अस्ति तया क्रियया कञ्चन फलं तु, किञ्चित् फलं तु उत्पद्यते एव। उदाहरणार्थम् अत्र पच धातुः इति गृह्णामः तर्हि पच धातोः फलं किम्? अत्र उक्तमस्ति विशदीकरणम् इत्युक्ते मृदुत्वम् आनेतव्यम्। पचनक्रियया तण्डुलम् अस्ति चेत् तण्डुलस्य मृदुत्वं, विशदीकरणं, विक्लित्तिः इति भिन्नानि पदानि अत्र उपयुक्तानि, किन्तु सामान्यतः अर्थः अस्ति साफ्ट्नेस् इति भवति तण्डुलस्य इति फलं। तर्हि तद् फलानुगुणं, तद् फलानुकूलं क्रिया अपि भवेतेव, तेन एव तत्र फलं प्राप्यते, तत् फलं प्राप्यते। यथा पात्रम् आनेतव्यं, तत्र जलं स्थापितव्यं, तस्मात् तण्डुलान् क्षिप्त्वा तस्य चुल्लौ स्थाप्य पचनक्रिया भवति, तस्य नाम अस्ति व्यापारः इत्यपि अस्माभिः द्रष्टुम् अस्ति। स्पष्टम्? प्रत्येकस्य धातोः अर्थद्वयं, फलम् इति प्रथमः अर्थः, फलम् अनुसृत्य फलानुकूलव्यापारः अपि अस्ति एव, तद् व्यापारः इति अर्थः। पच धातोः अस्माभिः दृष्टमस्ति, फलमस्ति विक्लित्तिरूपं फलं, तदनुकूलव्यापारः च अस्ति तस्यैव धातुः इति स्पष्टं। तस्य विषये न कोऽपि क्लेशः? अन्य धातुः द्रक्ष्यामः। गम् धातुः। गम् धातोः फलं किं? यदा बालकः विद्यालयं गच्छति तर्हि तत्र संयोगरूपं फलम्, उत्तरे तत्र अन्यदपि पदं स्थापयितुं शक्नुमः, उत्तरदेशसंयोग इति वदति। उत्तरदेशे इत्युक्ते बालः यत्र कुत्रापि कुत्र गच्छति, बालकः विद्यालयं गच्छति, तर्हि
उत्तरदेशः इत्युक्ते किं? विद्यालयः अस्मिन् उदाहरणे। विद्यालयस्य संयोगं कस्य? बालकस्य। गमनक्रियया किं भवति? बालकः गृहात् बहिः गच्छति, विद्यालयं प्रति गच्छति, कालानन्तरं विद्यालयं सः प्रविशति, विद्यालये प्रविशति। तेन किम् अभवत्? बालकस्य विद्यालयस्य च संयोगः अभवत् खलु, द्वयोः संयोगः अभवत्। तर्हि साक्षात् बालकस्य क्रियया संयोगः कुत्र अभवत्? विद्यालये अभवत्। फलं किम् अस्ति? विद्यालयस्य संयोगः इति फलम्, उत्तरदेशसंयोगः। तर्हि सः एव फलमत्र, उत्तरदेशसंयोग इति फलम्। महोदय, तत्र उत्तरदेशः इति किमपि सूक्ष्मार्थः भवति वा? दक्षिणदिश्यां न न तत्र भवतु, उत्तरदिश्याम्। उत्तर इत्यनेन तत्र दिशः किमपि नास्ति। उत्तर इत्युक्ते तदनन्तरम्। ओ अस्तु, पूर्वभागम् उत्तरभागं तादृशं। सत्यं, तावदेव। पूर्व उत्तरः। पूर्वे बालकः कुत्र आसीत्? गृहे आसीत्। तदनन्तरम् उत्तरदेशः किम् अस्ति? कः अस्ति? विद्यालयः, तावदेव। तत्र दक्षिणोत्तर पूर्व पश्चिम इत्यादि तादृशं किमपि नास्ति। तर्हि उत्तरदेशसंयोगरूपं फलं गम् धातोः। तदनुकूलव्यापारः च। व्यापारः किं किं भवति? पादौ निक्षिप्य सः चलति, चलन तत्र तया क्रियया सह कालान्तरेण विद्यालये प्रविशति इति क्रिया, तः सः व्यापारः इत्यपि स्पष्टम्। तथैव वर्धते इति धातुः वर्धनरूपं, व्रधधातुः, तस्य फलं किमस्ति? वर्धनं, वृक्षस्य वर्धनं। तदनुकूलव्यापारः अपि भवेत् खलु, तत्र जलसिञ्चनं भवति, वृक्षस्य वर्धनं भवति, सः व्यापारः इति विषयः, तत्र किमपि नास्ति क्लेशकरः। अत्र अन्यः विषयः किमस्ति? यदि वयम् एतादृशानि वाक्यानि द्रक्ष्यामः, पाचकः ओदनं पचति अथवा पचते, पच धातुः उभयपदी धातुः, तस्मात् तस्य रूपद्वयमपि भवितुम् अर्हति। पचति भवतु, पचते वा भवतु। पचति इति रूपं वयं द्रक्ष्यामः चेत् अस्माकं मनसि स्पष्टता जायते यत् अत्र लट् लकारः अस्ति, कश्चन कर्ता अस्ति, सः पचनक्रिया करोति, तस्य एकवचनमपि अस्ति। एतादृशं सर्वम् अस्माभिः जायते। कर्ता जायते, कालः लट् लकारः जायते, संख्याबोधमपि जायते। स्पष्टं? ति इति प्रत्ययेन, ति इति तिङ् प्रत्ययः, ति अथवा ते वा भवतु, तिङ् प्रत्ययः। एतेन तिङ् प्रत्ययेन कर्तुः कालस्य संख्यायाः च बोधः जायते, बोधः भवति अस्माकं मनसि इत्येव अत्र विषयः। वचनस्य अपि भवति किल महोदय? तत्र तुः कालः संख्या एव वा? वचनम् एव संख्या किल? न, प्रत्ययेन। अहं किम् उक्तवान्? प्रत्ययेन, ति अथवा ते। प्रत्ययेन संख्या इति उक्तं तत्र, तदेव वचनं। वचनम्, अस्तु, वचनं वदतु अथवा संख्या भवतु, कर्तुः संख्या वदतु, स एव अर्थः। प्रत्ययेन अर्थत्रयं ज्ञायते, धातोः फलं व्यापारश्च ज्ञायते, स एव विषयः। तथैव पाचकेन तण्डुलः पच्यते इत्यत्रापि किं भवति? ते इति प्रत्ययः, तेन किं किं ज्ञायते अस्माभिः? कर्म अस्ति किञ्चित्, कालः, वर्तमानकालः, संख्या च, सर्वं ज्ञानं भवति अत्र। स्पष्टं? आम्। कर्तरि कर्मणि सः एव भेदः अत्र, किन्तु तिङ् प्रत्ययेन एतस्य सर्वस्य ज्ञानं भवति इत्येव विषयः। तर्हि विकरणप्रत्ययः मध्ये तिष्ठति, तस्य किं प्रयोजनं? तद् न सूचितं। तस्य अत्र किमपि नास्ति चिन्ता। विकरणप्रत्ययः भवतु, अङ्गकार्यं भवतु, तस्य विषयस्य अत्र किञ्चित् नास्ति विषयः। केवलं तिङ् प्रत्ययेन किं ज्ञानं भवति इत्येव अस्माभिः ज्ञेयमत्र। तदनन्तरं कारकाणि, क्रियान्वयी कारकम् इति उक्तमस्ति पूर्वमेव। तच्च कारकं षोडा इत्युक्ते षड्विधा अत्र दृष्टं खलु अस्माभिः। कर्तृ, कर्म, करण, सम्प्रदान,
एतेषां व्याख्या संज्ञा अपि अनन्तरं द्रक्ष्यामः, किन्तु अत्र षोडा कारकाणि सन्ति। तदपि अत्र स्पष्टमस्ति। तदनन्तरम् अत्र कर्ता इति कारकं, स्वतन्त्रः कर्ता इति पाणिनीयसूत्रमस्ति। स्वतन्त्रः कर्ता इति पाणिनीयसूत्रं प्रथमोऽध्याये चतुर्थे पादे कारकप्रकरणमस्ति। अहं पूर्वमपि उक्तवान्, यद्यपि अस्माभिः विभक्तिः पूर्वे पठिताः, किन्तु यदि विषयं द्रक्ष्यामः तर्हि प्रथमं कारकं पठित्वा कारकानुगुणं विभक्तिं कुर्मः। अन्यानि अपि प्रयोजनानि सन्ति विभक्तीनां, तस्य नाम उपपदविभक्तयः इति अस्ति। प्रश्नः वा? अवगतम्। के आगतवन्तः अन्ये? एकनिमिषम्। गुरुराज महोदय, स्मिता महोदय, युबि महोदय न दृश्यते अत्र। सः उक्तवान् अद्य न आगन्तुं शक्नोति इति। ओहो, अस्तु। तर्हि स्वतन्त्रः कर्ता इति पाणिनीयसूत्रम्। तत्र किं भवति? अत्र मुख्यविषयः अस्ति धातोः अर्थः फलं व्यापारश्च इति अस्माभिः दृष्टमस्ति। तर्हि तत्र व्यापारः यः अस्ति तस्य व्यापारस्य आश्रयः कः इति प्रश्नः। व्यापारः यः अस्ति तस्य व्यापारस्य आश्रयः कः इति प्रश्ने सति तस्य उत्तरं यदस्ति तस्य कर्तृकारकसंज्ञा। उदाहरणार्थं बालः खादति, खाद धातोः अर्थः भक्षणक्रिया। सा क्रिया कुत्र भवति? तस्य अर्थद्वयं खलु, खाद धातोः अपि खादनम् इति तस्य फलं, तदनुगुणक्रिया अपि भवति। सा क्रिया कुत्र भवति? तर्हि बाले अस्ति। तर्हि क्रियायाः इत्युक्ते व्यापारस्य आश्रयः, यद्यपि अत्र क्रियायाः इति उक्तमस्ति, धातोः यः व्यापारः अर्थः तस्य आश्रयः कः इति प्रश्ने सति तस्य उत्तरं यदस्ति तस्य कर्तृकारकसंज्ञा भवति। अतः बालः कर्ता। तथैव लिख् धातोः लेखनक्रिया, सा क्रिया कुत्र भवति? वटौ अस्ति, तस्मात् वटुः कर्ता। वटुः इत्युक्ते किम्? बालकः यस्य उपनयनम् अभवत्, ब्रह्मचर्यः अस्ति। सत्यं, ब्रह्मचारी इति वदतु, वटुः भवतु। तर्हि क्रिया तस्मिन् भवति, तस्मात् कारणात् सः कर्ता। तथैव प्रकाशते, अत्र प्रकाशनक्रिया, सा क्रिया सूर्ये अस्ति, तस्मात् सूर्यः आश्रयः, सूर्यः कर्ता। स्पष्टम्? अग्रे कर्म इत्यस्य विषये अत्र किमस्ति? सूदः तण्डुलं पचति, सूदः पाचकः किमपि चिन्तयन्तु। पचनक्रिया, तत्र पच धातोः फलं किं? विक्लित्तिरूपफलं। व्यापारः कः? विक्लित्तिरूपफलनकूलक्रिया या कापि भवति सा पचनक्रिया, पाकक्रिया। पाकक्रियायाः आश्रयः सूदः, अतः सूदः कर्ता। तर्हि महोदय तत्र मृदुत्वम् इति उक्तं, किन्तु ऐस् केक् वा तादृशं कुर्मः चेत् तत्र मृदुत्वं न, किञ्चित् कठिनमेव भवति किल महोदय? फ्रीज़र् कार्यं कुर्मः तदपि पचति इति वक्तुं शक्नुमः वा? शक्नुमः। तदनुगुणं तत्र फलस्य अपि भिन्ना संज्ञा भवितुम् अर्हति, किन्तु धातोः किञ्चित् फलं तु अस्ति एव, तदेव चिन्तयतु। तर्हि अत्र धातोः विक्लित्तिरूपं फलं पच धातोः, तदनुकूलक्रिया च अस्ति। क्रियायाः आश्रयः सूदः। ध्यानेन शृण्वन्तु, अत्र क्रियायाः आश्रयः सूदः। अस्य धातोः फलनुकूल या क्रिया अस्ति तस्याः आश्रयः सूदः, किन्तु फलं कुत्र भवतु इति
कर्तुः इच्छा अस्ति इति चिन्तयन्तु। विशदीकरणं मृदुत्वम् इति पचक्रियायाः फलं, तत् फलं कुत्र भवतु इति सूदस्य इच्छा अस्ति इति चिन्तयामः चेत् तस्य उत्तरं किं प्राप्स्यामः? तण्डुले भवतु इति। उत्तमं, तण्डुले भवतु। तर्हि फलाश्रयः कः अत्र? तण्डुलः। फलाश्रयः तण्डुलः, क्रियाश्रयः सूदः। तर्हि फलाश्रयः यः अस्ति तस्य कर्मकारकसंज्ञा। स्पष्टं? फलं यत्र सम्बन्धं भवतु इति कर्ता इच्छति तस्य कर्मसंज्ञा भवति। तत्रापि कर्तुः इच्छा किमस्ति इत्यस्य अस्माभिः ज्ञानं भवतु। कर्तुः इच्छा किमस्ति, कर्तुः फलं कुत्र भवतु इति इच्छति, तस्य विषये अस्ति। कर्तुः ईप्सिततमं कर्म, न तु केवलं कर्माश्रयः फलाश्रयः कर्म इति। कर्तुः ईप्सिततमम् इत्युक्ते फलम् अत्र भवतु इति कर्ता इच्छति, तस्य कर्मसंज्ञा। तर्हि किम् उक्तमस्ति? फलं यत्र सम्बन्धं भवतु इति इच्छति कर्ता, तत् कर्मसंज्ञां प्राप्नोति। अस्मिन् उदाहरणे तण्डुलः फलाश्रयः, मृदुत्वं तण्डुले भवतु इति सूदस्य इच्छा अस्ति, तस्मात् कारणात् तण्डुलस्य कर्मसंज्ञा। स्पष्टम्? तथैव अन्यानि अपि उदाहरणानि। बालः गमनक्रिया करोति, तया गमनक्रियया संयोगफलम् उत्तरदेशसंयोगफलं कुत्र भवतु इति बालस्य इच्छा ग्रामे भवतु इति। तस्मात् कारणात् ग्रामः फलाश्रयः, तथैव ग्रामः कर्मकारकम्। स्पष्टं वा? आम्। तथैव चैत्रः कश्चन कूपं खनति। खननक्रिया इत्युक्ते अवधारणं, स्फोटनं भवतु, तस्य विशदीकरण पृथक् करणं भवतु इति खननक्रिया, मैनिंग, डिगिंग। तर्हि तया क्रियया अवधारणरूपं फलं कुत्र भवतु इति चैत्रस्य इच्छा, कूपे भवतु इति। कूपे भवतु इति। तस्मात् कारणात् फलाश्रयः कूपः, तर्हि कूपः कर्मसंज्ञां कर्मकारकत्वं प्राप्नोति। तथैव अन्यानि उदाहरणानि। एतावत् अस्माभिः दृष्टम् अस्ति। स्पष्टम्? महोदय, एकः प्रश्नः। क्रियान्वयी कारकम् इति उक्तवान्, तर्हि फलस्य मुख्यत्वं कुत्र अस्ति? तदपि कारकसंज्ञा किमर्थं न प्राप्नोति? प्राप्नोति एव खलु। फलमेव इत्युक्ते कर्मफलाश्रयः कर्म, व्यापारः अस्ति, कर्तृत्वं भवति, तादृशं भवान् उक्तवान्। फलमेव साक्षात् कारके कुत्र तिष्ठति? न, तत्र किं भवति, यत् वाक्यं द्रक्ष्यामः चेत्, अत्र वाक्यं पश्यन्तु किमपि। अत्र वाक्यमस्ति खलु, अत्र कश्चन क्रिया अस्ति, कश्चन क्रिया अस्ति। तया क्रियया कानि पदानि, कथं तेषाम् अन्वयः इति प्रश्नः। तस्य प्रश्नस्य उत्तरं अस्माभिः प्राप्तव्यं। तस्मात् कारणात् एतत् सर्वं निरूपणम्। धातोः अर्थः कः, केन अर्थेन कस्य पदस्य कः सम्बन्धः इति सौकर्यं भवतु अस्माकं कृते। तस्मात् कारणात् अत्र धातोः अर्थद्वयम् इति सर्वम् अस्माभिः चिन्तनम्। स्पष्टम्? अर्थबोधनाय अनयोः किञ्चित् अपि पदम् अत्र गृहीत्वा तस्य पदस्य क्रिया सह अन्वयः कथं भवति, सम्बन्धः कथं भवति इति ज्ञानबोधनार्थं तत्र धातोः कीदृशाः अर्थाः भवन्ति, केन अर्थेन केन पदेन सम्बन्धः भवति, एतादृशं सर्वं चिन्तनम्।
तर्हि कर्मस्य इदम् अवधेयम् एतावत्पर्यन्तम् अस्माभिः पठितमस्ति। अग्रे पठेम। विद्यामहोदय इदानीं पठतु कृपया। इदम् अवधेयम् सर्वेषां धातूनाम् अर्थः फलं क्रिया च धातवश्च सकर्मकाः अकर्मकाश्चेति द्विधा। तत्र सकर्मकधातुः यदा प्रयुज्यते तदा फलम् एकत्र भवति, क्रिया अन्यत्र भवति। फलं यत्र भवति सः कर्म, अतः एव फलाश्रयः कर्म इत्युच्यते। क्रिया यत्र भवति सः कर्ता, अतः एव क्रियाश्रयः कर्ता इत्युच्यते। यथा सूदः तण्डुलं पचति। पच् धातोः अर्थः विक्लिप्तिरूपं फलं, तदनुकूलक्रिया च। विक्लिप्तिः तण्डुले, अतः तण्डुलः कर्म। क्रिया सूदे, अतः सूदः कर्ता। अकर्मकधातुः यदा प्रयुज्यते तदा फलं क्रिया च कर्तरी एव भवतः। यथा चन्द्रः वर्धते। वृद् धातोः अर्थः वृद्धिरूपं फलं, तदनुकूलक्रिया च। भयमपि कर्तरी चन्द्रे एव वर्तते। तर्हि अत्र सकर्मकधातुः अकर्मकधातुः अनयोः कः भेदः इत्यस्य विषये अत्र स्पष्टतया उक्तमस्ति। कः नाम अकर्मकधातुः, तस्य व्याख्या का अस्ति इति अत्र अस्ति स्पष्टता। तर्हि वदतु कोऽपि। फलं क्रिया च कर्तरि एव भवति, तादृशः धातुः अकर्मकः धातुः। कर्तरि इति समानस्थले आम् कस्मिन्नेव यदि धातोः फलं व्यापारः द्वयोः आश्रयः एकमेव अस्ति चेत् सः अकर्मकधातुः। उदाहरणार्थं चन्द्रः वर्धते, अत्र वृद् धातुः। वृद् धातोः अर्थद्वयम्। यथा सर्वेषां धातूनाम् अर्थद्वयम्, तथा वृद् धातोः अपि अर्थद्वयम्। एकः अर्थः फलं, वृद्धिरूपं फलम्। अन्यः अर्थः व्यापारः, वृद्धिरूपफलनुकूलक्रिया, तस्य व्यापारः। एका अस्ति क्रिया, द्वितीयः अस्ति फलम्। अत्र फलं क्रिया कुत्र भवति? चन्द्रे एव भवति। वर्धनक्रिया कुत्र भवति? चन्द्रे एव भवति। वर्धनक्रियायाः फलं किं? वर्धनम्। स्पष्टं? वर्धनम् इति फलं। तत् फलं कुत्र प्राप्यते? चन्द्रे एव। तर्हि फलश्च फलं व्यापारः च द्वयोः आश्रयः चन्द्रः एव। समानमेव आश्रयः अस्ति चेत् तादृशः धातुः अकर्मकधातुः। तस्य यदि सकर्मकधातोः उदाहरणं रक्षामः चेत् तेन बहु स्पष्टता, इतोपि स्पष्टता भवेत्। अत्र पचति इति धातुः, पच् धातुः, तस्यापि फलमस्ति विक्लिप्तिरूपं, क्रिया अस्ति पचनक्रिया। पचनक्रियायाः आश्रयः सूदः। विक्लिप्तिरूपं फलं, फलाश्रयः तण्डुलः। तर्हि तस्य एव धातोः अर्थद्वयम्। एकः फलं, द्वितीयः व्यापारः। फलम् अस्ति एकस्मिन् स्थाने, क्रिया भवति द्वितीये स्थाने। तस्मात् पच् धातुः सकर्मकः। स्पष्टं? फलाश्रयः क्रियाश्रयः भिन्ने कारके भवति चेत् सः धातुः सकर्मकः। यत्र एकस्यैव धातोः फलाश्रयः क्रियाश्रयः च एकमेव स्थाने भवति तर्हि सः धातुः अकर्मकः इति शास्त्रोक्तव्याख्या।
स्पष्टम्? यत्र सकर्मकः धातुः अस्ति किन्तु कर्म नास्ति तादृशकर्मणि प्रयोगे किं वक्तुं शक्नुमः? द्रक्ष्यामः अग्रे फलम् आगच्छति। अस्ति। एकनिमिषम् अग्रे सर्वाणि उदाहरणानि आगच्छति। एतावत्पर्यन्तं यद् दत्तमस्ति तस्य विषये प्रश्नः अस्ति वा न वा इति द्रक्ष्यामः पूर्वं। पुनः एकवारं वदतु महोदय, स्पष्टमेव परन्तु एकस्य धातोः अर्थद्वयं फलं व्यापारः च। उदाहरणार्थं पच धातोः फलं विक्लित्तिरूपं, व्यापारः पचनक्रिया। यदि फलम् आश्रयः द्वयोः आश्रयः समानमेव अस्ति चेत् सः धातुः अकर्मकः। यदि आश्रयो भिन्नौ स्तः तर्हि सः धातुः सकर्मकः। उदाहरणार्थं पच धातोः फलं विक्लित्तिरूपं तण्डुले अस्ति। पच धातोः क्रिया पचनक्रिया सूदे भवति। फलम् अस्ति तण्डुले, क्रिया भवति सूदे। तर्हि आश्रयस्थानौ भिन्नौ स्तः अत्र, तस्मात् कारणात् पच धातुः सकर्मकः। स्पष्टम्? भिन्नम् उदाहरणमस्ति व्रद धातोः। व्रद धातोः अपि फलं किमस्ति? वृद्धिरूपं फलम्। क्रिया किमस्ति? तदनुकूलक्रिया। वर्धनार्थे या कापि क्रिया भवतु सा क्रिया व्रद धातोः। तर्हि व्रद धातोः फलं वृद्धिरूपं तदनुकूलवृद्धिक्रिया द्वे अपि चन्द्रे एव भवतः, एकस्मिन्नेव स्थाने। तस्मात् कारणात् व्रद धातुः अकर्मक धातुः। महोदय, वृद्धि इत्युक्ते सर्वदा बृहत् एव भवति वा? नो चेत् फ्यूषन् इव कार्यं यत्र शैलजा महोदय एकनिमिषम्। विद्या महोदय प्रश्नस्य समाधानं प्राप्तं वा न वा इति। आम् महोदय, अकर्मक सकर्मक द्वयोः भेदः स्पष्टः वा? अत्र अन्तिमवाक्ये एतद् उभयमपि कर्तरि चन्द्रे एव वर्तते इत्येव किल? फलम् अनन्तरं व्यापारं चन्द्रे एव भवति। सत्यम्। एतद् उभयं तत् अत्र के ते? फलम् अनन्तरं व्यापारः। फलं व्यापारः च। एतदुभयमपि कुत्र? चन्द्रे एव वर्तते। तस्मात् कारणात् वृद् धातुः अकर्मक धातुः। चन्द्रः कर्तृकारकमस्ति, तस्मात् कारणात् कर्तरि चन्द्रे इति उक्तमस्ति। किन्तु अत्र मुख्यविषयः किमस्ति? एतद् उभयमपि चन्द्रे एकस्मिन् एव वर्तते, तस्मात् वृद् धातुः अकर्मक धातुः। स्पष्टम्। अस्तु। शैलजा महोदय, कः प्रश्नः? अहं ज्ञातुम् इच्छामि, वृद्धि इत्युक्ते सर्वदा बृहत् करणीयमेव वा, नो चेत् विपरीतरीत्या अपि वृद्धिः भवितुं शक्यते वा? यदा न्यूक्लियर् रियाक्टर् तादृशं फ्यूषन् कार्यं भवति, तत्र फ्यूस् भवति, तत्र लघुत्वं प्राप्नोति। भवतु नाम तत्र अत्र अस्माकं विषये धातु अर्थः नास्ति महोदय। अस्माकं विषयः धातुः कश्चन धातुः अस्ति चेत् सः अकर्मकः वा सकर्मकः वा कथं वा निर्णेतव्यं, सः विषयः। कोऽपि अन्य उदाहरणम् अस्ति वा महोदय? अकर्मक धातुः वर्धते। हसति अस्ति। तर्हि तस्य फलं किं? हसनक्रिया। तस्य हसनक्रिया इत्युक्ते किं? यत्र अस्माकं मुखे स्नायुः अस्ति, मुखमस्ति, तस्य किञ्चित् विपरीतरूपं भवति हसनकाले, सा क्रिया। दन्तानां प्रदर्शनम् इत्यपि सा सर्व हसनफलनकूलक्रिया। हसनफलनकूलक्रिया हस धातोः दन्तानां प्रदर्शनं, तत्र स्नायोः भिन्ना रचना, एतादृशी सर्वा क्रिया तत्र भवति। रोदनम् अपि किल?
अस्तु अस्तु, तदपि अकर्मक एव। तर्हि अत्र हस् धातोः हसनं फलं कुत्र भवति? यदि चिन्तयतु रमेशः हसति, तर्हि हसनक्रियायाः आश्रयं रमेशः, आश्रयः रमेशः, फलमपि रमेश एव, सारि फलाश्रयः अपि रमेशः एव। हसनक्रियायाः तत् कारयति किल महोदय हसनं? एकनिमिषं। हसनक्रियायाः यत् तत्र या क्रिया भवतु सा क्रिया रमेशः करोति, किन्तु सुरेशः हसनफलं प्राप्नोति इति नास्ति खलु। सः एव आश्रयः, फलाश्रयः क्रियाश्रयः रमेशः एव, तस्मात् कारणात् हस् धातुः अकर्मकः। इदानीं कः प्रश्नः? फलस्य विषये हसनस्य फलं किमर्थम् उमेशः अपि न प्राप्तुं शक्नोति वा? रमेशः हसति, उमेशः अपि हसनस्य फलं प्राप्नोति एव किल। यः पश्यति सः अपि किञ्चित् अनुभवति किल। न जानीमः, ते तस्य रमेशस्य हसनेन सुरेशस्य मनसि खेदः अपि भवेत्, वयं न जानीमः खलु। तथा निश्चयं न वक्तुं शक्नुमः। केवलं रमेशस्य हसनम् इत्येव हस् धातोः फलम्। अस्तु, स्पष्टं वा शैलजा महोदय, पेमाराज महोदय? आम् महोदय। तर्हि अग्रे सरेम। अस्ति वयं यद्यपि सकर्मक अकर्मक इति पठितवन्तः, तदा क्रियापदस्य विषये एव आसीत्, किन्तु धातु विधा इति न आसीत् किल। धातुः सकर्मकः वा विकर्मकः इति न पठितवन्तः इति विषय आशयः वा? आमामाम्, आरम्भिकस्तरे तु क्रियापदस्य विषये एव चर्चा भवति खलु। क्रियापदं दृष्ट्वा तत्र धातुः अस्ति, धातुः अर्थः अस्ति, एतादृशं पठनं तु इदानीमेव। आम्, धातुपाठे अपि धातोः विधाः इति पश्यामः चेत् सेट् अनेट् अथवा परस्मैपदी आत्मनेपदी तावदेव भवति, किन्तु सकर्मकधातु अकर्मकधातु इति न भवति। सकर्मक अकर्मक अपि दत्तमस्ति इति मन्ये, नास्ति वा? न दृष्टवती महोदय, न जानामि। एकनिमिषम्, अत्र यदि दृश्यामः उदाहरणार्थं धातुपाठे कश्चन धातु पच् धातु एव अकर्मकः इति उक्तम् अस्ति। आम्, सकर्मक अकर्मकम् अस्ति, अत्र अस्ति खलु। अस्तु अस्तु, सकर्मक अस्ति। द्विकर्मत्वस्य विषये किञ्चित् नास्ति अत्र, तस्य विषये अग्रे द्रक्ष्यामः। कुत्रचित् कर्मद्वयमपि भवति, कदा भवति तस्य इति द्रक्ष्यामः। एतावत् स्पष्टं वा? तर्हि अग्रे पठेम। तर्हि स्मिता महोदय एव पठतु अग्रे कृपया। करणं साधकतमं करणं क्रियासिद्धौ प्रकृष्टोपकारकं कारकं करणसंज्ञां स्यात् इति सूत्रार्थः। यत् स्वव्यापार समानन्तरमेव फलोत्पादकं तत्करणमिति फलितोऽर्थः। फलितः अर्थः किम् अस्ति? साधकतमं करणमिति सूत्रं कारकप्रकरणे। तस्य कारकमिति पदं साक्षात् अष्टाध्याय्यां नास्ति। तर्हि केवलं करणम् इत्यस्य संज्ञा कृता अस्ति, साधकतमं करणम् इति प्रथमोऽध्याये एव। विभक्तिप्रकरणम् अनन्तरम् आगच्छति, प्रायः द्वितीये तृतीये अध्याये वा कुत्रचित् अस्ति। आरम्भे कारकं किति इति स्पष्टं कृतमस्ति पाणिनिना महर्षिणा। तत्र साधकतमं करणं क्रियासिद्धौ प्रकृष्टोपकारकं कारकं करणसंज्ञं स्यात् इति सूत्रार्थः। इत्युक्ते किं? प्रकृष्ट उपकारकम् इत्युक्ते किम्? उपकरणम् इति जानन्ति वा सर्वे? उपकरणम् इत्युक्ते साधनं।
तर्हि प्रकृष्ट उपकारकं यदस्ति, यत् मुख्यसाधनं यदस्ति तस्य करणकारकसंज्ञा भवति इति सूत्रार्थः। तस्य च अत्र निरूपणम् अस्ति। स्वव्यापारसमनन्तरमेव फलोत्पादकं, फलस्य उत्पादनं भवति। कदा भवति इत्युक्ते तत्र किंचित् उपकारकमस्ति, तस्य व्यापारं यदा भवति तस्य व्यापारस्य समाप्तेः क्षणे एव फलस्य उत्पादनं भवति इति अर्थः। तर्हि उदाहरणानि द्रक्ष्यामः। तो अग्रे स्मिता महोदय। यथा रामः बाणेन रावणं हन्ति। हन् धातोरर्थः प्राणवियोगरूपं फलं तदनुकूलक्रिया च। हननक्रियाश्रयः रामः, अतः सः कर्ता। प्राणवियोगरूपं फलं रावणे अस्ति। फलाश्रयत्वात् रावणः कर्मः। धनुषः मुक्तः बाणः गच्छन् रावणं विद्यति, प्रविशति। समनन्तरमेव प्राणवियोगः फलं रावणे भवति। बाणस्य प्रवेशनव्यापारसमनन्तरमेव प्राणवियोगरूपं फलम् उत्पन्नम्। अतः बाणः स्वव्यापारसमनन्तरम् एव प्राणवियोगरूपफलोत्पादकः अस्तीति बाणः करणम्। अतः पृष्ठोपकारकं नाम स्वव्यापारसमनन्तरं फलोत्पादकम् एव इति ज्ञेयम्। उत्तमं। तर्हि समनन्तरम् इत्युक्ते इमिडियेट्लि आफ्टर्, इमिडियेट्लि आफ्टर् आङ्ग्लभाषायां समनन्तरं, साक्षात् तदनन्तरं। तर्हि अत्र किं किं भवति? हन् धातुः, हन् धातोः अर्थः फलं व्यापारः इति अर्थद्वयम्। तत्र फलं किमस्ति? हन् धातोः प्राणवियोगरूपं फलं। हन् धातोः फलं किं? प्राणवियोगरूपं। तस्यापि भिन्नानि अपि अर्थानि भवन्तु, तस्य चिन्ता मास्तु। साक्षात् प्राणवियोगरूपः भवति चेदेव हन् धातुः इति वा प्रश्नाः भवितुमर्हन्ति, तस्य चिन्ता मास्तु। अस्मिन् उदाहरणस्य विषये यदि चिन्तयामः चेत् अत्र हन् धातुः अर्थः प्राणवियोगरूपं। वियोग इत्युक्ते प्राणः देहात् निर्गच्छति। उत्तमं। प्राणाः देहात् निर्गच्छन्ति, तर्हि प्राणवियोगरूपं फलं। तदनुकूलक्रिया च हन् धातुः एव। का क्रिया सा? हननक्रिया। यत्किमपि या कापि भवतु, हननक्रिया अपि भवति एव। तर्हि सा हननक्रिया। अत्र हननक्रियायाः आश्रयः कः? रामः। अतः सः कर्ता, सः रामः कर्ता। हन् धातोः फलं प्राणवियोगरूपं कुत्र भवतु इति इच्छति? प्राणवियोगरूपं फलं सः रावणे भवतु इति इच्छति खलु। तस्मात् कारणात् फलाश्रयः कः अत्र? रावणः। तर्हि फलाश्रयत्वात् रावणः कर्मकारकम्। स्पष्टम्। एतावत्पर्यन्तं तु अस्माभिः पूर्वमेव दृष्टमस्ति, नूतनविषयः नास्ति एतावत्पर्यन्तम्। अत्र किं भवति अग्रे? धनुषः मुक्तः बाणः। धनुषः इति पञ्चमी, धनुषः पञ्चमी। तस्मात् मुक्तः बाणः गच्छन् किं करोति? रावणं विद्यति, प्रविशति। समनन्तरमेव तस्मिन् एव क्षणे प्राणवियोगः रावणे भवति। तस्मिन् एव क्षणे इत्युक्ते तत्रापि चिन्ता मास्तु, तस्मिन् एव क्षणे भवति वा किञ्चित् कालपर्यन्तं रावणः तत्र दुःखेन तत्र तिष्ठति, अनन्तरं प्राणः गच्छति इत्यस्य विषये चिन्ता मास्तु। अत्र अर्थः कः? बाणः गच्छन् रावणं प्रविशति, समनन्तरमेव प्राणवियोगः फलं रावणे भवति। तर्हि किं? बाणस्य प्रवेशनव्यापार समनन्तरमेव प्राणवियोगरूपं फलम् उत्पन्नम्। हन् धातोः फलं प्राणवियोगरूपं फलं। तत्फलं कदा उत्पद्यते इत्युक्ते अत्र बाणस्य प्रवेशनव्यापार समनन्तरमेव। अतः
बाणः स्वव्यापारसमनन्तरम् एव प्राणवियोगरूपफलोत्पादकः अस्ति। तस्मात् कारणात् बाणः करणम्। स्पष्टम्? बाणस्य किञ्चित् कश्चन व्यापारः अस्ति, तस्य व्यापारसमनन्तरं हन् धातोः फलं प्राणवियोगरूपफलं तत्फलं जायते। तस्मात् कारणात् बाणः अत्र करणकारकसंज्ञां प्राप्नोति। अतः प्रकृष्ट उपकारकं नाम, प्रकृष्ट इत्युक्ते तस्य आवश्यकता अस्ति। अत्र प्रकृष्ट उपकारकं नाम स्वव्यापारसमनन्तरं फलोत्पादकम्। अत्रैव व्याख्या अस्ति खलु। प्रकृष्टोपकारकम् इत्यस्य का व्याख्या कृता अस्ति अत्र? स्वव्यापारसमनन्तरं फलोत्पादकं प्रकृष्टोपकारकम्। तत् किमस्ति अस्मिन् वाक्ये? बाणः। तस्मात् कारणात् बाणस्य करणकारकसंज्ञा। स्पष्टं वा? तर्हि अग्रिमम् उदाहरणं गुरुराज महोदय पठतु। अत्र देवदत्तः। देवदत्तः परशुना वृक्षं छिनत्ति। छिन्धातोरर्थः छिद्धातोरर्थः विदारणरूपफलं तदनुकूलक्रिया च। क्रियाश्रयो देवदत्तः कर्ता। विदारणरूपं फलं वृक्षे अस्ति, अतः फलाश्रयत्वात् वृक्षः कर्म। देवदत्तः हस्ताभ्यां परशुम् उपरि नीत्वा अधः पातयति। अनेकशः उपरिनयनादः पातनव्यापारसमनन्तरम् एव वृक्षे विदारणं रूपं फलम् उत्पन्नम्। अतः परशुः स्वव्यापारसमनन्तरम् एव विदारणरूपफलोत्पादकः अस्ति इति परशुः करणम्। उत्तमम्। तर्हि अत्र परशुना इति विहाय अन्यानि पदानि अस्माभिः पूर्वाणि एव तेषां प्रयोजनं दृष्टमस्ति। छिद्धातुः, तस्य विदारणरूपफलं, विदारणरूपम् इत्युक्ते भेदनं। छिद्धातुः भेदनं विदारणरूपफलं तदनुकूलक्रिया च। तर्हि फलाश्रयः कः अत्र? वृक्षः। क्रियाश्रयः देवदत्तः इति स्पष्टमस्ति। किन्तु सा क्रिया यद्भवति छिद्धातोः, सा क्रिया का अत्र उक्तमस्ति। देवदत्तः हस्ताभ्यां परशुम् उपरि नीत्वा अधः पातयति। अनेकशः वारं वारम् उपरिनयन अधःपातन व्यापारसमनन्तरमेव विदारणरूपं फलं वृक्षे उत्पन्नम्। अतः परशुः स्वव्यापारसमनन्तरम् एव विदारणरूपफलोत्पादकः अस्ति। तस्मात् परशुः करणम्। स्पष्टम्? अग्रे अनन्तरं तत्र एव किञ्चित् क्लेशः वर्तते। बहुवारं सः व्यापारं करोति, अनन्तरमेव छेदनं भवति किल महोदय? तावदेव। तदनन्तरमेव इत्युक्ते व्यापारे न भवति। तथा न। यथा चिन्तयतु, बालकः पादाभ्यां विद्यालयं गच्छति। द्वौ पादौ एकं पादं स्थापयित्वा द्वितीयः पादः उपरि उत्थाय अधः निक्षिप्य वारं वारं बहुवारं पादाभ्याम् अथ इतस्ततः संस्थाप्य एव अन्ततः बालकः विद्यालयं गच्छति। तर्हि पादाभ्याम् इति करणं तत्रापि। तावदेव। अस्तु अग्रे। इत्युक्ते शीघ्रम् इति न, तस्मिन् समये इति न। तस्मिन् समये इति न, तथा सुलभ अर्थगमनार्थम् अहं तस्मिन् समये इति उक्तवान्। किन्तु करणव्यापारसमनन्तरं, अत्र यत्किमपि अस्ति तस्य व्यापारं भूत्वा एव मुख्य उपकारकं यदस्ति तस्य व्यापारसमनन्तरमेव, तस्य अनन्तरमेव, तस्य व्यापारं यदा समाप्तिः भवति व्यापारस्य, तदनन्तरं फलोत्पत्तिः भवति इति अर्थः। तस्मिन्नेव क्षणे इति न, अहं पूर्वमपि उक्तवान् खलु। तर्हि तत्र व्यापारः अपि एकस्मिन् क्षणे एव भवति इति न, व्यापारस्य अवधिः अपि बहु भवितुम् अर्हति।
किन्तु तद् व्यापारस्य समाप्तिः यदा भवति तेन व्यापारेण एव फलोत्पत्तिः भवति इति अर्थः। अत्र बालः पादाभ्यां गृहं गच्छति इत्येव अस्ति, तर्हि भवती एव पठतु अत्र। बालः पादाभ्यां गृहं गच्छति। गम् धातोरर्थः उत्तरदेशसंयोगः, तदनुकूलक्रिया च। क्रियाश्रयः बालः कर्ता, संयोगरूपं फलं गृहे अस्ति, अतः फलाश्रयत्वात् गृहं कर्म। बालः पादौ उद्धृत्य निक्षिपति। अनेकशः उद्धरण निक्षेपन व्यापार समनन्तरमेव गृहे संयोगः उत्पन्नः, अतः पादौ स्वव्यापार समनन्तरमेव संयोगरूपफलोत्पादकौ स्तः इति पादौ करणम्। स्पष्टम्? उत्तमम्। अग्रे अस्ति सम्प्रदानम् इति कर्तृकारकं, कर्मकारकं, करणकारकम् इति कारकत्रयम् अस्माभिः दृष्टं। चतुर्थं कारकम् अस्ति सम्प्रदानम् इति। तस्य विषये शैलजा पेमराजु महोदय पठतु। अत्र पचनकार्ये अग्निः करणम् अस्ति वा? भवति। यदि सर्वत्र किं भवति, यः लेखकः कविः यः कोऽपि लिखति तस्य विवक्षा का इति मुख्यविषयः। यः लिखति तस्य विवक्षा का इति मुख्यविषयः। यदि सः लेखितुम् इच्छति, सूदः अग्निना तण्डुलं पचति, सूदः अग्निना तण्डुलं पचति, तत्र अग्निः करणम्। यदि सः वक्तुम् पात्रेण पचति, तत्र पात्रः। सत्यं, पात्रं जलेन अपि भवति, सर्वं भवति। जलेन, चमसेन, पात्रेण, सर्वं हस्तेन सः वक्तुम् इच्छति, तस्य का विवक्षा। कवेः विवक्षानुगुणं सः यत् किमपि वाक्यं लिखति, तं वाक्यं दृष्ट्वा तस्य अर्थबोधनार्थम् एतत् सर्वम्। तर्हि कविः एव ब्रह्मस्यापि अपेक्षया श्रेष्ठः। सत्यम् इति काव्यप्रकाशे मम्मटाचार्येण उक्तमस्ति। सम्प्रदानं कर्मणा समभिप्रैतिः प्रैति समभिप्रैति कर्मणा यमभिप्रैति स सम्प्रदानं। कर्मणा यमभिप्रैति स सम्प्रदानम् इति सूत्रार्थः। कर्मणा सम्बन्धुः यम् अभिप्रैति इच्छति सः सम्प्रदानं स्यादिति फलितार्थः। देश्यं सम्प्रदानमिति तात्पर्यार्थः। यथा पिता मोदकं बालाय ददाति, दादार्थवार्थः। हस्तादौ स्थापनरूपं फलं, तदनुकूलक्रिया च। दानक्रियाश्रयः पिता कर्ता, स्थापनारूपं फलं मोदके, अतः मोदकः कर्मः। कर्मभूतेन तेन मोदकेन पिता कं सम्बन्धुम् अभिप्रैति। कर्मभूतेन मोदकेन बालं सम्बन्धुम् अभिप्रैति, अतः सः बालः सम्प्रदानं भवति। कर्मभूतं वस्तु यम् अधिगच्छति सः सम्प्रदानं भवति। अत्र कर्मभूतं वस्तु मोदकः बालकम् अधिगच्छति, अतः बालः सम्प्रदानम्। यथा वा अग्रिमं तत्र स्थगयामः। अधिगच्छति इत्युक्ते अनुसर, अधिगच्छति इत्यस्य
अनुसरणं करोति। न न तत्र सूक्ष्मार्थः अपि अस्ति। अभिप्रैति इच्छति, तत्र गन्तुम् इच्छति इत्यपि अर्थः अस्ति। अत्र किं किं भवति? पिता मोदकं बालाय ददाति, दा धातुः। दा धातोः अपि अर्थद्वयम् एकमस्ति स्थापनरूपं फलं। कुत्र स्थापनरूपं? हस्तादौ। उदाहरणार्थं किमपि भवतु, तस्य स्थापनरूपं फलं दा धातोः फलं, तदनुकूलक्रिया च। यदि मोदकं स्थाल्याम् अस्ति तर्हि स्थालीतः मोदकं गृहीत्वा हस्तेन बालकस्य हस्तौ स्थापनम् इति सर्वा क्रिया स्थापनरूपफलस्य सा क्रिया अस्ति। तर्हि तस्याः क्रियायाः आश्रयः कः? पिता। तस्मात् पिता कर्ता, कर्तृकारकं पिता। स्थापनरूपं फलं कुत्र भवतु? मोदके। मोदकम् इति मोदकः कर्म कारकम्। अत्र नूतनविषये किमस्ति? कर्मभूतेन मोदकेन। कर्मभूतेन तेन मोदकेन इत्युक्ते कर्मभूत इत्युक्ते किम्? अत्र मोदकं कर्मभूतम् इत्युक्ते कर्मसंज्ञा जाता तस्य। मोदकं कर्मभूतम्। इदानीं कर्मभूतेन तेन मोदकेन पिता कं सम्बन्धुम् अभिप्रैति? अभिप्रैति इत्युक्ते इच्छति। अभिप्रैति इत्यस्य अर्थः इच्छति। मोदकेन पिता कं सम्बन्धुम् अभिप्रैति? उत्तरमस्ति मोदकेन पिता बालं सम्बन्धुम् अभिप्रैति। तर्हि अत्रापि कर्तुः विवक्षा का इत्यस्यैव प्राधान्यम्। अत्रापि कर्ता पिता मोदकेन बालं सम्बन्धुम् अभिप्रैति, अतः बालः सम्प्रदानसंज्ञां प्राप्नोति, सम्प्रदानं भवति। तर्हि तस्य व्याख्या अत्र कृता अस्ति। कर्मभूतं वस्तु यम् अधिगच्छति सः सम्प्रदानं भवति। अत्र कर्मभूतं वस्तु मोदकः बालकम् अधिगच्छति, अतः बालः सम्प्रदानम्। स्पष्टम्? महोदय, तर्हि सर्वेषां धातूनामपि यथा सम्प्रदानं कर्तुं शक्नुमः। यथा पूर्वं वाक्यमासीत् रामः बाणेन रावणं हन्ति। अहं वक्तुं शक्नोमि रामः हननेन रावणाय मरणं ददाति, तादृशं वक्तुं शक्नोमि किल? ददाति अस्ति चेत् आम्। सर्वदा अहं सम्प्रदानं कर्तुं शक्नुमः, उत्पत्तिं कर्तुं शक्नोमि वा? सर्वेषां धातूनां तादृशं सर्वदा भवति वा न वा इति निश्चयेन न वक्तुं शक्नोमि। कुत्रचित् भवितुम् अर्हति तथा। फलम् इति पृथक्तया चिन्तयित्वा कर्मफलमेव तत्र सम्प्रदानमपि उत्पादुं शक्नोमि भवेत् तावत्। आमामां कर्मफलं पृथक्तया चिन्तयित्वा तद् फलं ददामि इति भवितुम् अर्हति। तर्हि अत्र साधारण उदाहरणमस्ति, पिता मोदकं बालाय ददाति। तस्य विषये स्पष्टता वा? अग्रिमम् उदाहरणं बहु उत्तममस्ति। जेके महोदय पठतु। ददाति इति स्थापनक्रिया, स्थापनम् इति स्थापनरूपं तथैव दत्तमस्ति। परिवर्तनं भवति वा वाक्ये? अत्र अस्मिन् वाक्ये ददाति इति स्थापनं फलं, परन्तु कुत्रापि अन्यत्र फलं भिन्नरीत्या भवति वा? एकः धातोः भवितुमर्हति, भवितुमर्हति, सत्यं। किन्तु प्रायः दा धातु अस्ति चेत् किञ्चित् वस्तु कस्मैश्चित् गच्छति। वस्त्राणि रजकाय ददाति। रमेशः वस्त्राणि रजकाय ददाति। वस्त्राणि सन्ति पूर्वे रमेशस्य पार्श्वे, तानि वस्त्राणि सः रजकाय ददाति। तर्हि वस्तु रमेशतः रजकं प्रति गच्छति, अधिगच्छति, तावदेव अस्ति सर्वत्र। कर्णः
कुण्डलानि ददाति, कुण्डले ददाति ब्राह्मणाय विप्राय। तस्य अन्यत् किञ्चित् अर्थः कुत्रचित् भवितुम् अर्हति, निश्चयेन वक्तुं न शक्नुमः, किन्तु प्रायः धातुः यत्रापि दृश्यते तत्र किञ्चित् वस्तु कश्चन कस्मैश्चित् ददाति इत्येव दृश्यते प्रायः पैटर्न् तु। अत्र अग्रिमम् उदाहरणमस्ति बहु उत्तमं, तत्रापि स्पष्टता भवेत्। पठतु जेकि महोदय। खण्डिकोपाध्यायः शिष्याय चपेटां ददाति। खण्डिकोपाध्याय नाम्ना कश्चन उपाध्याय इत्युक्ते किम्? शिक्षकः। शिक्षकः इति चिन्तयतु। चपेटा इत्युक्ते किम्? मुखे मारयति। आमामां, मराठी भाषां चापट् इति वदति। जानाति वा कोऽपि अत्र मराठी भाषां? तर्हि चपेटा इति संस्कृतशब्दः मुख्यं। खण्डिकोपाध्याय कश्चन अध्यापकः, सः किं करोति? शिष्याय चपेटां ददाति। एतादृशं कार्यं भारतदेशे एव भवति, अत्र भवितुं नार्हति। मलयाळे किमस्ति चपेटा? स्लाप्। मलयाळे न, आङ्ग्लभाषया तत्। मलयाळं भाषायां किम् अस्ति इति सा पृच्छति। मलयाळ ते प्रायः चपेटां न ददाति, ते उत्तमं न ददाति। अग्रे सरेम। धात्वार्थः संयोगरूपं फलं तदनुकूलव्यापारश्च। क्रियाश्रयः खण्डिकोपाध्यायः कर्ता। एकनिमिषम्, अत्र दा धातोः संयोगरूपं फलं दत्तमस्ति विद्यामहोदय। अत्र तस्यैव धातोः स्थापनरूपम् इति न उक्तम्। संयोगरूपं सामान्य सः एव अर्थः। स्थापनरूपं संयोगरूपं यत्र स्थाप्यते तत्र संयोगः अपि भवति, किन्तु सन्दर्भानुगुणं भिन्नतया वक्तुं शक्नुमः। तस्यैव धातोः यत्र स्थापनं भवति, तस्य शिष्यस्य कपोले प्रायः स्थापनं भवति, अध्यापकस्य हस्तस्य संयोगः भवति, तर्हि अत्र संयोगरूपं फलं। चपेटा अत्र अग्रे पुरतः नास्ति। भवतः पुरतः अस्ति वा पुस्तकं वा नास्ति? पुस्तकमस्ति वा? सर्वेषां हस्ते अस्ति वा? आम् आम् अस्ति महोदय। अत्रापि अस्ति। एकनिमिषं। दृश्यते वा अत्रापि? आम् दृश्यते। पश्यतु। चपेटा नाम किम्? प्रसृत करतल इत्युक्ते किम्? करतलमस्ति एतादृशं, प्रसृत भवति चेत् चपेटा। प्रसृत इत्युक्ते स्प्रेड् औट्। ट्रेडिशनल् चपेटा अस्ति इति। आधुनिककाले तादृशं न भवति। संयोगरूपं फलं चपेटायाम्, अतः चपेटा कर्म भवति। कर्मभूतया चपेटया कं सम्बन्धुम् अभिप्रैति। कर्मभूतया चपेटया शिष्यम् अभिसम्बन्धुम् अभिप्रैति, अतः शिष्यः सम्प्रदानम्। कर्मभूता चपेटा शिष्यं खलु अधिगच्छति, अतः सः सम्प्रदानम्। स्पष्टं वा? अत्र मोदकस्य विषयः नास्ति, चपेटायाः विषयः अस्ति। चपेटा कर्मभूता, सा कर्मभूता चपेटा कम् अधिगच्छति? शिष्यम् अधिगच्छति। अधिगच्छति मीन्स् लाइक follows willingly or fondly। शिष्यम् अधिगच्छति, अतः सः सम्प्रदानम् इच्छति, तत्र गन्तुम् इच्छति, अभिप्रैति। स्पष्टं? खण्डकोपाध्यायः चपेटा इच्छति वा कर्तुः इच्छति वा? कर्ता इच्छति वा? कर्ता इच्छति। तर्हि तस्य परिणामं किं भवति? कर्मभूता चपेटा शिष्यम् अधिगच्छति। कः इच्छति? कर्ता इच्छति। किम् इच्छति? कर्मभूता चपेटा शिष्यम् अधिगच्छतु इति कर्ता इच्छति। स्पष्टं? कर्मभूतया चपेटया कं सम्बन्धम् अभिप्रैति। अत्र अस्मिन् वाक्ये किमस्ति कर्ता? खण्डकोपाध्याय।
खण्डकोपाध्यायः कर्मभूतया च पेटया शिष्यं सम्बन्धुम् अभिप्रैति तस्मात् कारणात् शिष्यः सम्प्रदानम्। स्पष्टं वा? अग्रे अन्य कोऽपि अस्ति वा? गुरुमहोदय, गुरुमहोदय एकवारं पठितवान् खलु? तर्हि विद्यामहोदय। चैत्रः रजकाय वस्त्रं ददाति। धातार्थः अधीनीकरणं तदनुकूलक्रिया च। अत्र अधीनीकरणम् इति भिन्न अर्थ। अधीनीकरणम् इत्युक्ते किम्? अधीन इत्युक्ते धीयते, ट्रान्स्फर ओनरशिप। Transfer ownership. Until you get back the clothes from the washer in India, you don't know whether you will get them or not. अत्र धात्वर्थः अधीनीकरणम्। क्रियाश्रयः चैत्रः कर्ता। अधीनीकरणरूपं फलं वस्त्रे, अतः वस्त्रं कर्म। कर्मभूतेन वस्त्रेण कं सम्बन्धुम् अभिप्रैति। कर्मभूतेन वस्त्रेण रजकं सम्बन्धुम् अभिप्रैति, अतः रजकः सम्प्रदानम्। कर्मभूतं वस्त्रं रजकं खलु अधिगच्छति, अतः रजकः सम्प्रदानम्। स्पष्टमेव? अग्रिमं पठतु। राजा विप्राय गां ददाति। दातावर्तः स्वस्वत्वनिवृत्तिपूर्वक परस्वत्वारोपणम्। पुनरेकवारं पठतु। धात्वर्थः किम्? सत्वनिवृत्ति पूर्वक परस्वत्व आरोपणम्। स्वस्वत्व इत्युक्ते ओनरशिप ऑफ oneself, towards oneself. स्वत्वनिवृत्ति सत्वारोपणम्। स्वस्वत्वनिवृत्ति पूर्वक परस्वत्व आरोपणम् इत्युक्ते एषा गौ पूर्वं मम आसीत्, इदानीम् एकवारं दानक्रिया भवति चेत् तदनन्तरं सा गौ मम नास्ति, विप्रस्य अस्ति। तेन किं भवति? ओनरशिप ट्रांसफर भवति कंप्लीटली। स्वस्वत्व निवृत्ति, निवृत्ति इत्युक्ते डिसोल्यूशन, एलिमिनेशन ऑफ ओनरशिप। स्वस्वत्व निवृत्ति पूर्वक परस्वत्व आरोपणम्। स्पष्टम्? Slightly complicated it is mentioned because there is a particular viprayagam dadati दानक्रिया भवति। अत्र पूर्वस्मिन् उदाहरणे केवलम् अधीनीकरणं भवति, पुनरागच्छति न भवति। पुनरागच्छेत् इति आशा भवति तस्य मनसि। किञ्चित् आशा अस्ति तस्य मनसि पुनरागच्छेत् एतानि वस्त्राणि इति, किन्तु अत्र तादृशं नास्ति। स्वस्वत्वनिवृत्तिपूर्वक परस्वत्वारोपणं भवति, तदनुकूलक्रिया च। तर्हि तादृशक्रियां सर्वदा परस्मैपदी एव भवति वा महोदय? सत्वनिवृत्तिपूर्वक परस्वत्वारोपणं क्रिया, या क्रिया अस्ति तादृशक्रियापदानि सर्वदा परस्मैपदीरूपमेव भवति वा? तथा पूर्वं कदाचित् आसीत् इति मया श्रुतमस्ति, इदानीं तु तथा न दृष्टं मया। कुत्रचित् पठितं तादृशम् आसीत् पूर्वम् इति। अस्तु, तर्हि अत्र अर्थः धातोः एव सूक्ष्मतया भिन्न अर्थः अत्र उक्तः अस्ति। अग्रे पठतु महोदय। दानक्रियाश्रयः राजा कर्ता। स्वस्वत्वनिवृत्तिपूर्वक परस्वत्वारोपणं गवि, अतः गौः कर्म। कर्मभूतया गावा राजा कं सम्बन्धुम् अभिप्रैति। कर्मभूतया गावा विप्रं
अभिसम्बन्धुम् अभिप्रैति अतः विप्रः सम्प्रदानम् कर्मभूता गौः विप्रं खलु अधिगच्छति अतः विप्रः सम्प्रदानम् अत्र गौः इति स्त्रीलिङ्गपदं तस्य तृतीया एकवचनरूपं गवा गौः तस्य तृतीया एकवचनं गवा कर्मभूतया गवा विप्रम् अभिसम्बन्धुम् अभिप्रैति तस्मात् कर्मभूता आकारान्त स्त्रीलिङ्ग गौः विप्रम् अधिगच्छति अतः विप्रः सम्प्रदानं स्पष्टम् तर्हि अपादानं पञ्चनिमिषाणि सन्ति तस्य विषये अग्रे गुरुराज महोदय पठतु अपादानं ध्रुवमापये पादानम् अपायः विश्लेषः ध्रुवम् अवधीभूतम् अपायः विश्लेषः इत्युक्ते पृथक्करणम् अपायः इत्युक्ते पृथक्करणं विश्लेषः अपायः यद्यपि अत्र अपायः इत्यस्य अर्थः विश्लेषः इति दत्तमस्ति प्रायः विश्लेषस्य अर्थः अपि वयं न जानीमः यदि जानीमः चेत् सम्यक् एव किन्तु विश्लेषः इत्युक्ते पृथक्करणं भेदनं भेदः भवति भिन्नता भवति ध्रुवम् इत्युक्ते अवधिभूतम् इत्युक्ते अग्रे पठतु तेन स्पष्टं विश्लेषे साध्ये अवधिभूतं कारकम् अपादानं स्यात् इति सूत्रार्थः विभागाश्रयः अपादानं भवति इति फलितार्थः यथा तत्र विभागाश्रयः अपादानं विभागस्य आश्रयः यः तस्य अपादानं कारकसंज्ञा यथा पठतु अग्रे यथा पर्णं वृक्षात् पतति पत धातोरर्थः अधोदेशसंयोगरूपं फलं तद् अनुकूलक्रिया च पतनक्रियाश्रयः पर्णं कर्तृ अवधिभूतः विभागाश्रयः वृक्षः अतः वृक्षः अपादानम् यत्र अपादानस्य प्रसक्तिः तत्र द्वयोः संयुक्तयोः विभागः भवेत् एव यथार्थ संयुक्तयोः वृक्षपर्णयोः विभागः जातः अस्ति अत्र एतावत्पर्यन्तं स्पष्टम् अस्ति वा पत धातोः फलं किम् अस्ति अत्र अस्ति विश्लेष अपाय न अत्र अधोदेश संयोगरूपम् अधोदेश इत्युक्ते वृक्षस्य अधः यः देशः देश इत्युक्ते स्थानं तत्र भारतदेशः एतादृशं नास्ति देशविशेषः नास्ति केवलं सामान्यतया देशः इत्युक्ते स्थानम् इति अधोदेशः वृक्षस्य अधः यः स्थानं यत् स्थानम् अधोदेश अधोदेशसंयोगरूपं फलं पतधातुः अत्र अस्मिन् उदाहरणे तदनुकूलक्रिया च इत्युक्ते तत्र इतस्ततः गत्वा अन्ततः पर्णम् अधोदेशे पतति खलु तर्हि तदनुकूलक्रिया च तर्हि पतनक्रिया कुत्र भवति कस्मिन् भवति पर्णे भवति तस्मात् कारणात् पर्णस्य कर्तृकारकसंज्ञा आश्रयः विभागाश्रयः तर्हि तत्र विभागः भवति खलु कयोः विभागः भवति वृक्षस्य पर्णस्य च वृक्षस्य पर्णस्य च विभागः भवति किन्तु तयोः एकः अवधिभूतः अस्ति एकः निर्गच्छति अवधिभूत इत्युक्ते सः तत्रैव तिष्ठति सः विभागस्य आश्रयः भवति अतः वृक्षः अपादानम् नो चेत् द्वयोः अपि विभागः भवति एव कथं वा वयं वदामः अपादानं संज्ञा वृक्षस्य पर्णस्य न इति प्रश्नः उदेति अत्र यथा अत्र संयुक्तयोः वृक्षपर्णोः विभागः जातः अस्ति तर्हि अत्र शङ्का अस्ति तत्र शङ्कायाः समाधानमस्ति पठतु अग्रे विभागः वृक्षे पर्णे च अस्ति विभागस्य द्विनिष्ठत्वात् अतः पर्णम् अपि विभागाश्रयः एव इत्यतः पर्णम् अपि कुतः अपादानं न भवति इति शङ्का जायते तत्र इदं समाधानं पर्णं यथा विभागाश्रयः तथा पतनक्रियाश्रयः अपि अतः
विभागाश्रयत्वात् पर्णम् अपादानसंज्ञकम् पतनक्रियाश्रयत्वात् कर्तृसंज्ञकम् अपि एकस्य एव द्वयोः प्रसक्तौ परसंज्ञा एव कर्तव्या अष्टाध्याय्याम् अपादानसंज्ञायाम् अपेक्षया कर्तृसंज्ञा एव परा अतः पर्णस्य कर्तृसंज्ञा एव न तु अपादानसंज्ञा अत्र प्रमाणम् विप्रतिषेधे परं कार्यम् इति सूत्रम् यथा वा तर्हि विप्रतिषेधे परं कार्यम् इति सूत्रमस्ति। तत् सूत्रं किं वदति? यत्र कुत्रापि एकस्य एव संज्ञा प्रसंगे वा विधिकार्ये द्वयानां सूत्राणां प्रसक्तिः अस्ति चेत् परं कार्यम् अस्माभिः चेतव्यम्। तर्हि अत्र विषयः किमस्ति? यत्र विभागः भवति द्वयोः वस्तुनोः विभागः भवति खलु। अत्र विभागः वृक्षे पर्णे च अस्ति। विभागः वृक्षे अपि अस्ति, पर्णे अपि अस्ति। किमर्थम् इत्युक्ते विभागस्य द्विनिष्ठत्वात्। यत्र कुत्रापि विभागः अस्ति तत्र वस्तुद्वयं तु आवश्यकमेव। द्विनिष्ठत्वात् इत्युक्ते तत्र द्वयोः अपि आवश्यकता अस्ति विभागप्रसङ्गे। अतः पर्णम् अपि विभागाश्रयः एव इत्यतः पर्णमपि कुतः अपादानं न भवति इति शङ्का जायते। शङ्कायाः अर्थः स्पष्टं वा? स्पष्टमिति मन्ये। कथं पर्णस्य अपादानसंज्ञा न भवति इति प्रश्नः। विभागः द्वयोः भवति, वृक्षस्य पर्णस्य च। तर्हि अस्माभिः किम् उक्तमस्ति? पतनक्रियाश्रयः पर्णं, विभागाश्रयः वृक्षः इति उक्तमस्ति खलु। अत्र विभागाश्रयः वृक्षः इति कथं वा वदामः? विभागाश्रयः पर्णम् इति वक्तुं शक्नुमः इति शङ्का। शङ्का इत्युक्ते प्रश्नः। प्रश्नः स्पष्टः वा? विभागाश्रयः वृक्षः इत्येव उक्तमस्ति, विभागाश्रयः पर्णम् इति कुतः न भवति इति शङ्का जायते। तस्य समाधानमस्ति, पर्णं यदा विभागाश्रयः तथा पतनक्रियाश्रयः अपि अस्ति। पतनक्रियाश्रयः वृक्षः अस्ति वा? वृक्षस्य पतनं तु न भवति, तत्र तु न कोऽपि शङ्का। पतनक्रियाश्रयः तु पर्णम् इति स्पष्टतः अस्ति। शङ्का कुत्र अस्ति? विभागाश्रयः वृक्षः अपि भवितुमर्हति, पर्णम् अपि भवितुमर्हति। तर्हि विभागाश्रयत्वात् पर्णम् अपादानसंज्ञकम्, पतनक्रियाश्रयत्वात् तस्य कर्तृसंज्ञकम्। पतनक्रिया आश्रयः कः? पर्णम्। तस्मात् कारणात् तस्य कर्तृसंज्ञा भवति इति स्पष्टमस्ति। एतत् पूर्वमपि दृष्टमस्ति अस्माभिः। अत्र नूतनविषयः किमस्ति? यः विभागाश्रयः तस्य अपादानसंज्ञा। यदि पर्णं विभागाश्रयः इति चिन्तयामः चेत् तस्य संज्ञाद्वयं भवति। एका संज्ञा का? पतनक्रियायाः आश्रयः पर्णं, तस्मात् पतनक्रियाश्रयत्वात् कर्तृसंज्ञा। यदि तस्य पर्णस्य एव विभागाश्रयत्वं यदि वयं चिन्तयामः चेत् तस्य अपादानसंज्ञा अपि भवति। तर्हि एकस्य एव द्वयोः प्रसक्तौ परसंज्ञा एव कर्तव्या। किमर्थं? तर्हि अष्टाध्याय्याम् अपादानसंज्ञायाः सूत्रं 424 अपेक्षया कर्तृसंज्ञायाः सूत्रं परा अस्ति 54। स्पष्टम्? अतः पर्णस्य कर्तृसंज्ञा एव न तु अपादानसंज्ञा इति समाधानम्। महोदय, परम् इति अस्ति चेत् पूर्वम् अपि अस्ति वा? अत्र पूर्वपरं तादृशम् अर्थम् अत्र, तादृश अर्थः। पूर्वं किम् अस्ति? पूर्वम् अत्र पूर्वसूत्रम्, अत्र सूत्रद्वयम्, अपादानसंज्ञासूत्रं, कर्तृसंज्ञासूत्रं। स्वतन्त्रः कर्ता इति एकमस्ति, तथैव ध्रुवमपाय अपादानम् इति अनन्तरमस्ति। 1424 इति अत्र दत्तमस्ति खलु। एतत् सूत्रं किं करोति? अपादानसंज्ञां करोति। संज्ञासूत्रम् एतत् 1424। तेन किं भवति? कस्य अपादानसंज्ञा भवतु इति एतत् सूत्रं वदति। स्पष्टम्?
अस्तु महोदय। कर्तृसंज्ञाविधायकसूत्रं स्वतन्त्रः कर्ता कुतः अस्ति अष्टाध्याय्याम्? अपादानसंज्ञा सूत्रस्य अपेक्षया अनन्तरम् आगच्छति अष्टाध्याय्यां, तस्य क्रमः। यत् सूत्रम् अनन्तरम् आगच्छति तस्य कार्यम् अस्माभिः ग्रहीतव्यं। विप्रतिषेधे परं कार्यम् इति परिभाषासूत्रम्। परिभाषासूत्रं किं करोति स्मरन्ति वा? यत्र कुत्रापि शङ्का भवति, क्लेशः शङ्का भवति, भवति। विप्रतिषेधे परं कार्यमिति परिभाषासूत्रम् अत्र समाधानं करोति। एतत् स्पष्टम्? अपादानसमये वयं प्रारम्भिकस्तरे एतदेव पठामः खलु, वृक्षात् पर्णं पतति तर्हि वृक्षात् इति भवति वृक्षस्य पञ्चमी विभक्तिः। तत्र न तु कारकस्य विषयः, न तु किमर्थं पर्णस्य पञ्चमी न भवति, एतत् किमपि प्रश्नः नास्ति तदा। स्पष्टं तर्हि महोदय अवधिभूतम् इत्युक्ते अत्र ध्रुवम् इत्येव, इत्युक्ते न चलति, अचलम् अस्ति इत्येव अर्थम्। अत्र विश्लेषे साध्ये अवधिभूतम् इत्युक्ते यः विभागाश्रयः अस्ति, न चलति इत्युक्ते तथापि नास्ति। यथा उदाहरणार्थम् अश्वात् वीरः पतति, तर्हि अश्वः अपि चलति, वीरः अपि चलति। रिलेटिवली वन इज मोर स्टेबल, स्टैटिक। ओके, स्टेशनरी बट रिलेटिवली। वृक्षः अपि तत्र चलति, तस्मात् क्षम्यताम्, अश्वः धावति, अश्वात् कश्चन पतति चेत् तत्र अश्वः अवधिभूतम्। स्पष्टम्? अस्तु, तर्हि एतत् अपादानस्य विषये अत्र स्थगयामः, अस्माकं समयः जातः। तर्हि तदनन्तरम् अधिकरणमेव करणमस्ति। तदनन्तरं प्रत्येकस्य कारकस्य विषये एकमेकं गृहीत्वा तत्र सूक्ष्मतया द्रक्ष्यामः, किं किं भवति, कदा कर्मसंज्ञा प्राप्नोति, कदा कारकसंज्ञा, करणसंज्ञा इति सर्वम् अग्रे सरेम। अग्रिमसप्ताहे कक्षा भविष्यति? न भवति महोदय, अग्रिमसप्ताहे अपि विरामः एव। अस्तु महोदय। अस्तु अस्तु, तर्हि एतस्य कारकपुस्तकस्य एव पठनं भवतु गृहकार्यरूपेण, रीतेन अग्रे गन्तुं शक्नुमः वेगेन। अस्तु, तर्हि अन्तिमां प्रार्थनां करोतु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। नमः सर्वेभ्यः। धन्यवादः। पुनर्मिलामः विरामकालानन्तरं। धन्यवादाः। धन्यवादः। धन्यवादः धन्यवादः महोदय।